अथातो वातव्याधिनिदानं व्याख्यास्यामः इति हस्माहुरात्रेयादयो महर्षयः। सर्वार्थानर्थकरणे विश्वस्यास्यैककारणम् अदुष्टदुष्टः पवनः शरीरस्य विशेषतः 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 स विश्वकर्मा विश्वात्मा विश्वरूपः प्रजापतिः स्रष्टा धाता विभुर्विष्णुः संहर्ता मृत्युरन्तकः स विश्वकर्मा विश्वात्मा विश्वरूपः प्रजापतिः स्रष्टा धाता विभुर्विष्णुः संहर्ता मृत्युरन्तकः स विश्वकर्मा विश्वात्मा विश्वरूपः प्रजापतिः स्रष्टा धाता विभुर्विष्णुः संहर्ता मृत्युरन्तकः स विश्वकर्मा विश्वात्मा विश्वरूपः प्रजापतिः स्रष्टा धाता विभुर्विष्णुः संहर्ता मृत्युरन्तकः तददुष्टौ प्रयत्नेन यतितव्यमतः सदा तस्योक्तं दोषविज्ञाने कर्म प्राकृतवैकृतम् तददुष्टौ प्रयत्नेन यतितव्यमतः सदा तस्योक्तं दोषविज्ञाने कर्म प्राकृतवैकृतम् तददुष्टौ प्रयत्नेन यतितव्यमतः सदा तस्योक्तं दोषविज्ञाने कर्म प्राकृतवैकृतम् समासाद्व्यासतो दोष भेदीये नामधाम च प्रत्येकं पञ्चधाचारः व्यापारश्चेह वैकृतम् समासाद्व्यासतो दोषभेदीये नामधाम च प्रत्येकं पञ्चधाचारो व्यापारश्चेह वैकृतम् समासाद्व्यासतो दोषभेदीये नामधाम च प्रत्येकं पञ्चधाचारो व्यापारश्चेह वैकृतम् तस्योच्यते विभागेन सनिदानं सलक्षणम् धातुक्षयकरैर्वायुः कुप्यत्यतिनिषेवितैः
तस्योच्यते विभागेन सनिदानं सलक्षणम् तस्योच्यते विभागेन सनिदानं सलक्षणम् धातुक्षयकरैर्वायुः कुप्यत्यतिनिषेवितैः धातुक्षयकरैर्वायुः कुप्यत्यतिनिषेवितैः तस्योच्यते विभागेन सनिदानं सलक्षणम् धातुक्षयकरैर्वायुः कुप्यत्यतिनिषेवितैः तस्योच्यते विभागेन सनिदानं सलक्षणम् धातुक्षयकरैर्वायुः कुप्यत्यतिनिषेवितैः चरन् स्रोतः सुरिक्तेषु चरन् स्रोतः सुरिक्तेषु भृशं तान्येव पूरयन् भृशं तान्येव पूरयन् तेभ्योऽन्यदोषपूर्णेभ्यः तेभ्योऽन्यदोषपूर्णेभ्यः प्राप्य वावरणं बली प्राप्य वावरणं बली चरन् स्रोतः सुरिक्तेषु भृशं तान्येव पूरयन् चरन् स्रोतः सुरिक्तेषु भृशं तान्येव पूरयन् तेभ्योऽन्यदोषपूर्णेभ्यः प्राप्य वावरणं बली तेभ्योऽन्यदोषपूर्णेभ्यः प्राप्य वावरणं बली चरन् स्रोतः सुरिक्तेषु भृशं तान्येव पूरयन् तेभ्योऽन्यदोषपूर्णेभ्यः प्राप्य वावरणं बली चरन् स्रोतः सुरिक्तेषु भृशं तान्येव पूरयन् तेभ्योऽन्यदोषपूर्णेभ्यः प्राप्य वावरणं बली तत्र पक्वाशये क्रुद्धः तत्र पक्वाशये क्रुद्धः शूलानाहान्त्रकूजनम् शूलानाहान्त्रकूजनम् मलरोधाश्मवर्ध्मार्षः मलरोधाश्मवर्धार्षः त्रिकपृष्ठकटिग्रहम् त्रिकपृष्ठकटीग्रहम् तत्र पक्वाशये क्रुद्धः शूलानाहान्त्रकूजनम् तत्र पक्वाशये क्रुद्धः शूलानाहान्त्रकूजनम् मलरोधाश्मवर्ध्मार्षस्त्रिकपृष्ठकटिग्रहम् मलरोधाश्मवर्ध्मार्षस्त्रिकपृष्ठकटीग्रहम् तत्र पक्वाशये क्रुद्धः शूलानाहान्त्रकूजनम् मलरोधाश्मवर्ध्मार्षस्त्रिकपृष्ठकटिग्रहम् तत्र पक्वाशये क्रुद्धः शूलानाहान्त्रकूजनम् मलरोधाश्मवर्ध्मार्षस्त्रिकपृष्ठकटीग्रहम् करोत्यधरकाये च करोत्यधरकाये च तांस्तान् कृच्छ्रानुपद्रवान् तांस्तान् कृच्छ्रानुपद्रवान् आमाशये त्रिड्वमथु आमाशये त्रिड्वमथु श्वासकाशविसूचिकाः श्वासकाशविसूचिकाः करोत्यधरकाये च तांस्तान् कृच्छ्रानुपद्रवान् करोत्यधरकाये च तांस्तान् कृच्छ्रानुपद्रवान् आमाशये त्रिड्वमथु श्वासकाशविसूचिकाः आमाशये त्रिड्वमथु श्वासकाशविसूचिकाः करोत्यधरकाये च तांस्तान् कृच्छ्रानुपद्रवान् आमाशये त्रिड्वमथु श्वासकाशविसूचिकाः करोत्यधरकाये च तांस्तान् कृच्छ्रानुपद्रवान् आमाशये त्रिड्वमथु श्वासकाशविसूचिकाः कण्ठोपरोधमुद्गारान् कण्ठोपरोधमुद्गारान् व्याधीनूर्ध्वं च नाभितः व्याधीनूर्ध्वं च नाभितः श्रोत्रादिष्विन्द्रियवधम् श्रोत्रादिष्विन्द्रियवधम् त्वचिस्फुटनरूक्षते त्वचिस्फुटनरूक्षते कण्ठोपरोधमुद्गारान् व्याधीनूर्ध्वं च नाभितः कण्ठोपरोधमुद्गारान् व्याधीनूर्ध्वं च नाभितः श्रोत्रादिष्विन्द्रियवधं त्वचिस्फुटनरूक्षते श्रोत्रादिष्विन्द्रियवधम् त्वचिस्फुटनरूक्षते कण्ठोपरोधमुद्गारान् व्याधीनूर्ध्वं च नाभितः श्रोत्रादिष्विन्द्रियवधं त्वचिस्फुटनरूक्षते कण्ठोपरोधमुद्गारान् व्याधीनूर्ध्वं च नाभितः
श्रोत्रादिष्विन्द्रियवधम् क्वचिस्फुटनरूक्षते रक्ते तीव्रारुजस्वापम् रक्ते तीव्रारुजस्वापम् तापं रागं विवर्णताम् तापम् रागम् विवर्णताम् अरूष्यन्नस्य विष्टम्भम् अरुंशन्नस्य विष्टम्भम् अरुचिं कृशतां भ्रमम् अरुचिम् कृशताम् भ्रमम् रक्ते तीव्रारुजस्वापं तापं रागं विवर्णताम् रक्ते तीव्रारुजस्वापम् तापम् रागम् विवर्णताम् अरूष्यन्नस्य विष्टम्भमरुचिं कृशतां भ्रमम् अरुंशन्नस्य विष्टम्भमरुचिम् कृशताम् भ्रमम् रक्ते तीव्रारुजस्वापं तापं रागं विवर्णताम् अरूष्यन्नस्य विष्टम्भमरुचिं कृशतां भ्रमम् रक्ते तीव्रारुजस्वापम् तापम् रागम् विवर्णताम् अरुंशन्नस्य विष्टम्भमरुचिम् कृशताम् भ्रमम् मांसमेदो गतो ग्रन्थीन् मांसमेदो गतो ग्रन्थीन् तोदाढ्यान् कर्कशान् श्रमम् गोदाढ्यान् कर्कशाश्रमम् गुर्वङ्गं चातिरुत्स्तब्धम् गुर्वङ्गम् चातिरुत्स्तब्धम् मुष्टिदण्डहतोपमम् मुष्टिदण्डहतोपमम् मांसमेदो गतो ग्रन्थीं स्तोदाढ्यान् कर्कशान् श्रमम् मांसमेदो गतो ग्रन्थीन् स्तोदाढ्यान् कर्कशान् श्रमम् गुर्वङ्गं चातिरुत्स्तब्धम् मुष्टिदण्डहतोपमम् गुर्वङ्गम् चातिरुत्स्तब्धम् मुष्टिदण्डहतोपमम् मांसमेदो गतो ग्रन्थीं स्तोदाढ्यान् कर्कशान् श्रमम् गुर्वङ्गं चातिरुत्स्तब्धम् मुष्टिदण्डहतोपमम् मांसमेदो गतो ग्रन्थीन् स्तोदाढ्यान् कर्कशान् श्रमम् गुर्वङ्गम् चातिरुत्स्तब्धम् मुष्टिदण्डहतोपमम् अस्थिस्थः सन्ध्यस्थि अस्थिस्थः सख्यसन्ध्यस्थि शूलं तीव्रं बलक्षयम् शूलम् तीव्रम् बलक्षयम् मज्जस्थोऽस्थिषु सौशिर्यम् मज्जस्थोऽस्तिषु सौशिर्यम् अस्वप्नं सन्ततामृजम् अस्वप्नम् सन्तताम् रुजम् अस्थिस्थः सन्ध्यस्थि शूलं तीव्रं बलक्षयम् अस्थिस्थः सख्यसन्ध्यस्ति शूलम् तीव्रम् बलक्षयम् मज्जस्थोऽस्थिषु सौशिर्यमस्वप्नं सन्ततामृजम् मज्जस्थोऽस्तिषु सौशिर्यमस्वप्नम् सन्तताम् रुजम् अस्थिस्थः सन्ध्यस्थि शूलं तीव्रं बलक्षयम् मज्जस्थोऽस्थिषु सौशिर्यमस्वप्नं सन्ततामृजम् अस्थिस्थः सख्यसन्ध्यस्ति शूलम् तीव्रम् बलक्षयम् मज्जस्थोऽस्तिषु सौशिर्यमस्वप्नम् सन्तताम् रुजम् शुक्रस्य शीघ्रमुत्सर्गम् शुक्रस्य शीघ्रमुत्सर्गम् सङ्गं विकृतिमेव वा सङ्गम् विकृतिमेव वा तद्वद्गर्भस्य शुक्रस्थः तद्वद्गर्भस्य शुक्रस्थः शिरास्वाध्मानरिक्तते शिरास्वाध्मानरिक्तते शुक्रस्य शीघ्रमुत्सर्गं सङ्गं विकृतिमेव वा शुक्रस्य शीघ्रमुत्सर्गम् सङ्गम् विकृतिमेव वा तद्वद्गर्भस्य शुक्रस्थः शिरास्वाध्मानरिक्तते तद्वद्गर्भस्य शुक्रस्थः शिरास्वाध्मानरिक्तते शुक्रस्य शीघ्रमुत्सर्गं सङ्गं विकृतिमेव वा तद्वद्गर्भस्य शुक्रस्थः शिरास्वाध्मानरिक्तते शुक्रस्य शीघ्रमुत्सर्गम् सङ्गम् विकृतिमेव वा तद्वद्गर्भस्य शुक्रस्थः शिरास्वाध्मानरिक्तते तत्स्थस्नावस्थितः कुर्यात् तत्स्थस्नावस्थितः कुर्यात् गृध्रस्यायामकुब्जताः गृध्रस्यायामकुब्जताः वातपूर्णधृतिस्पर्शम् वातपूर्णधृतिस्पर्शम् शोफं सन्धिगतो निलः शोफम् सन्धिगतो निलः
तत्स्थस्नावस्थितः कुर्याद्गृध्रस्यायामकुब्जताः तत्स्थस्नावस्थितः कुर्याद्गृध्रस्यायामकुब्जताः वातपूर्णधृतिस्पर्शं शोभं सन्धिगतो निलः वातपूर्णधृतिस्पर्शं शोभं सन्धिगतो निलः तत्स्थस्नावस्थितः कुर्याद्गृध्रस्यायामकुब्जताः वातपूर्णधृतिस्पर्शं शोभं सन्धिगतो निलः तत्स्थस्नावस्थितः कुर्याद्गृध्रस्यायामकुब्जताः वातपूर्णधृतिस्पर्शं शोभं सन्धिगतो निलः प्रसारणाकुञ्चनयोः प्रसारणाकुञ्चनयोः प्रवृत्तिं च सवेदनाम् प्रवृत्तिं च सवेदनाम् सर्वाङ्गसंश्रयस्तोद सर्वाङ्गसंश्रयस्तोद भेदस्फुरणभञ्जनम् भेदस्फुरणभञ्जनम् प्रसारणाकुञ्चनयोः प्रवृत्तिं च सवेदनाम् प्रसारणाकुञ्चनयोः प्रवृत्तिं च सवेदनाम् सर्वाङ्गसंश्रयस्तोदभेदस्फुरणभञ्जनम् सर्वाङ्गसंश्रयस्तोदभेदस्फुरणभञ्जनम् प्रसारणाकुञ्चनयोः प्रवृत्तिं च सवेदनाम् सर्वाङ्गसंश्रयस्तोदभेदस्फुरणभञ्जनम् प्रसारणाकुञ्चनयोः प्रवृत्तिं च सवेदनाम् सर्वाङ्गसंश्रयस्तोदभेदस्फुरणभञ्जनम् स्तम्भनाक्षेपणस्वाप स्तम्भनाक्षेपणस्वाप सन्ध्याकुञ्चनकम्पनम् सन्ध्याकुञ्चनकम्पनम् यदा तु धमनीः सर्वाः यदा तु धमनीः सर्वाः क्रुद्धोऽभ्येति मुहुर्मुहुः क्रुद्धोऽभ्येति मुहुर्मुहुः स्तम्भनाक्षेपणस्वाप सन्ध्याकुञ्चनकम्पनम् स्तम्भनाक्षेपणस्वाप सन्ध्याकुञ्चनकम्पनम् यदा तु धमनीः सर्वाः क्रुद्धोऽभ्येति मुहुर्मुहुः यदा तु धमनीः सर्वाः क्रुद्धोऽभ्येति मुहुर्मुहुः स्तम्भनाक्षेपणस्वाप सन्ध्याकुञ्चनकम्पनम् यदा तु धमनीः सर्वाः क्रुद्धोऽभ्येति मुहुर्मुहुः स्तम्भनाक्षेपणस्वाप सन्ध्याकुञ्चनकम्पनम् यदा तु धमनीः सर्वाः क्रुद्धोऽभ्येति मुहुर्मुहुः तदाङ्गमाक्षिपत्येषः तदाङ्गमाक्षिपत्येषः व्याधिराक्षेपकस्मृतः व्याधिराक्षेपकस्मृतः अधः प्रतिहतो वायुः अधः प्रतिहतो वायुः व्रजन्नूर्ध्वं हृदाश्रिताः व्रजन्नूर्ध्वं हृदाश्रिताः तदाङ्गमाक्षिपत्येष व्याधिराक्षेपकस्मृतः तदाङ्गमाक्षिपत्येष व्याधिराक्षेपकस्मृतः अधः प्रतिहतो वायुर्व्रजन्नूर्ध्वं हृदाश्रिताः अधः प्रतिहतो वायुर्व्रजन्नूर्ध्वं हृदाश्रिताः तदाङ्गमाक्षिपत्येष व्याधिराक्षेपकस्मृतः अधः प्रतिहतो वायुर्व्रजन्नूर्ध्वं हृदाश्रिताः तदाङ्गमाक्षिपत्येष व्याधिराक्षेपकस्मृतः अधः प्रतिहतो वायुर्व्रजन्नूर्ध्वं हृदाश्रिताः नाडीः प्रविश्य हृदयम् नाडीः प्रविश्य हृदयम् शिरः शङ्खौ च पीडयन् शिरः शङ्खौ च पीडयन् आक्षिपेत्परितो गात्रम् आक्षिपेत्परितो गात्रम् धनुर्वच्चास्य नामयेत् धनुर्वच्चास्य नामयेत् नाडीः प्रविश्य हृदयं शिरः शङ्खौ च पीडयन् नाडीः प्रविश्य हृदयम् शिरः शङ्खौ च पीडयन् आक्षिपेत्परितो गात्रं धनुर्वच्चास्य नामयेत् आक्षिपेत्परितो गात्रम् धनुर्वच्चास्य नामयेत् नाडीः प्रविश्य हृदयं शिरः शङ्खौ च पीडयन् आक्षिपेत्परितो गात्रं धनुर्वच्चास्य नामयेत् नाडीः प्रविश्य हृदयम् शिरः शङ्खौ च पीडयन्
आक्षिपेत्परितो गात्रम् धनुर्वच्चास्य नामयेत् कृच्छ्रादुच्छ्वसितस्तब्ध पृच्छादुच्छ्वसितिस्तब्ध स्रस्तमीलितदृक्ततः स्रस्तमीलितदृक्ततः कपोत इव कूजेच्च कपोत इव कूजेच्च निस्संज्ञः सोपतन्त्रकः निस्संज्ञः सोपतन्त्रकः कृच्छ्रादुच्छ्वसितस्तब्धस्रस्तमीलितदृक्ततः पृच्छादुच्छ्वसितिस्तब्धस्रस्तमीलितदृक्ततः कपोत इव कूजेच्च निस्संज्ञः सोपतन्त्रकः कपोत इव कूजेच्च निस्संज्ञः सोपतन्त्रकः कृच्छ्रादुच्छ्वसितस्तब्धस्रस्तमीलितदृक्ततः कपोत इव कूजेच्च निस्संज्ञः सोपतन्त्रकः पृच्छादुच्छ्वसितिस्तब्धस्रस्तमीलितदृक्ततः कपोत इव कूजेच्च निस्संज्ञः सोपतन्त्रकः स एव चापतानाख्यः स एव चापतानाख्यः मुक्ते तु मरुता हृदि मुक्ते तु मरुता हृदि अश्नुवीतमुहुस्वास्थ्यम् अश्नुवीतमुहुस्वास्थ्यम् मुहुरस्वास्थ्यमावृते मुहुरस्वास्थ्यमावृते स एव चापतानाख्यो मुक्ते तु मरुता हृदि स एव चापतानाख्यो मुक्ते तु मरुता हृदि अश्नुवीतमुहुस्वास्थ्यम् मुहुरस्वास्थ्यमावृते अश्नुवीतमुहुस्वास्थ्यम् मुहुरस्वास्थ्यमावृते स एव चापतानाख्यो मुक्ते तु मरुता हृदि अश्नुवीतमुहुस्वास्थ्यम् मुहुरस्वास्थ्यमावृते स एव चापतानाख्यो मुक्ते तु मरुता हृदि अश्नुवीतमुहुस्वास्थ्यम् मुहुरस्वास्थ्यमावृते गर्भपातसमुत्पन्नः गर्भपातसमुत्पन्नः शोणितातिस्रवोत्थितः शोणितातिस्रवोत्थितः अभिघातसमुत्थश्च अभिघातसमुत्थश्च दुश्चिकित्स्यतमो हि सः दुश्चिकित्स्यतमो हि सः गर्भपातसमुत्पन्नः शोणितातिस्रवोत्थितः गर्भपातसमुत्पन्नः शोणितातिस्रवोत्थितः अभिघातसमुत्थश्च दुश्चिकित्स्यतमो हि सः अभिघातसमुत्थश्च दुश्चिकित्स्यतमो हि सः गर्भपातसमुत्पन्नः शोणितातिस्रवोत्थितः अभिघातसमुत्थश्च दुश्चिकित्स्यतमो हि सः गर्भपातसमुत्पन्नः शोणितातिस्रवोत्थितः अभिघातसमुत्थश्च दुश्चिकित्स्यतमो हि सः मन्ये संस्तभ्यवातोऽन्तः मन्ये संस्तभ्यवातोऽन्तः आयच्छन्धमनीर्यदा आयच्छन्धमनीर्यदा व्याप्नोति सकलं देहम् व्याप्नोति सकलं देहम् जत्रुरायम्यते तदा जत्रुरायम्यते तदा मन्ये संस्तभ्यवातोऽन्तरायच्छन्धमनीर्यदा मन्ये संस्तभ्यवातोऽन्तरायच्छन्धमनीर्यदा व्याप्नोति सकलं देहं जत्रुरायम्यते तदा व्याप्नोति सकलं देहं जत्रुरायम्यते तदा मन्ये संस्तभ्यवातोऽन्तरायच्छन्धमनीर्यदा व्याप्नोति सकलं देहं जत्रुरायम्यते तदा मन्ये संस्तभ्यवातोऽन्तरायच्छन्धमनीर्यदा व्याप्नोति सकलं देहं जत्रुरायम्यते तदा अन्तर्धनुरिवाङ्गं च अन्तर्धनुरिवाङ्गं च वेगैस्तम्भं च नेत्रयोः वेगैस्तम्भं च नेत्रयोः करोति जृम्भां दशनम् करोति जृम्भां दशनम् दशनानां कफोद्गमम् दशनानां कफोद्गमम् अन्तर्धनुरिवाङ्गं च वेगैस्तम्भं च नेत्रयोः अन्तर्धनुरिवाङ्गं च वेगैस्तम्भं
स्तम्भम् च नेत्रयोः करोति जृम्भां दशनं दशनानां कफोद्गमम् करोति जृम्भाम् दशनम् दशनानाम् कफोद्गमम् अन्तर्धनुरिवाङ्गं च वेगैस्तम्भं च नेत्रयोः करोति जृम्भां दशनं दशनानां कफोद्गमम् अन्तर्धनुरिवाङ्गम् च वेगैस्तम्भम् च नेत्रयोः करोति जृम्भाम् दशनम् दशनानाम् कफोद्गमम् पार्श्वयोर्वेदनां वाक्य पार्श्वयोर्वेदनाम् वाक्य हनुपृष्ठशिरोग्रहम् हनुपृष्ठशिरोग्रहम् अन्तरायाम इत्येषः अन्तरायाम इत्येषः बाह्यायामश्च तद्विधः बाह्यायामश्च तद्विधः पार्श्वयोर्वेदनां वाक्यहनुपृष्ठशिरोग्रहम् पार्श्वयोर्वेदनाम् वाक्य हनुपृष्ठशिरोग्रहम् अन्तरायाम इत्येष बाह्यायामश्च तद्विधः अन्तरायाम इत्येष बाह्यायामश्च तद्विधः पार्श्वयोर्वेदनां वाक्यहनुपृष्ठशिरोग्रहम् अन्तरायाम इत्येष बाह्यायामश्च तद्विधः पार्श्वयोर्वेदनाम् वाक्य हनुपृष्ठशिरोग्रहम् अन्तरायाम इत्येष बाह्यायामश्च तद्विधः देहस्य बहिरायामात् देहस्य बहिरायामात् पृष्ठतो नीयते शिरः पृष्ठतो नीयते शिरः उरश्चोत्क्षिप्यते तत्र पुरश्चोत्क्षिप्यते तत्र कन्धरा चावमृद्यते कन्धरा चावमृद्यते देहस्य बहिरायामात् पृष्ठतो नीयते शिरः देहस्य बहिरायामात् पृष्ठतो नीयते शिरः उरश्चोत्क्षिप्यते तत्र कन्धरा चावमृद्यते पुरश्चोत्क्षिप्यते तत्र कन्धरा चावमृद्यते देहस्य बहिरायामात् पृष्ठतो नीयते शिरः उरश्चोत्क्षिप्यते तत्र कन्धरा चावमृद्यते देहस्य बहिरायामात् पृष्ठतो नीयते शिरः पुरश्चोत्क्षिप्यते तत्र कन्धरा चावमृद्यते दन्तेष्वास्ये च वैवर्ण्यम् दन्तेष्वास्ये च वैवर्ण्यम् प्रस्वेदस्रस्तगात्रता प्रस्वेदस्रस्तगात्रता बाह्यायामं धनुष्कम्भम् बाह्यायामम् धनुष्कम्भम् ब्रुवते वेगिनं च तम् ब्रुवते वेगिनम् च तम् दन्तेष्वास्ये च वैवर्ण्यं प्रस्वेदस्रस्तगात्रता दन्तेष्वास्ये च वैवर्ण्यम् प्रस्वेदस्रस्तगात्रता बाह्यायामं धनुष्कम्भं ब्रुवते वेगिनं च तम् बाह्यायामम् धनुष्कम्भम् ब्रुवते वेगिनम् च तम् दन्तेष्वास्ये च वैवर्ण्यं प्रस्वेदस्रस्तगात्रता बाह्यायामं धनुष्कम्भं ब्रुवते वेगिनं च तम् दन्तेष्वास्ये च वैवर्ण्यम् प्रस्वेदस्रस्तगात्रता बाह्यायामम् धनुष्कम्भम् ब्रुवते वेगिनम् च तम् व्रणं मर्माश्रितं प्राप्य व्रणम् मर्माश्रितम् प्राप्य समीरणसमीरणात् समीरणसमीरणात् व्यायच्छन्ति तनुं दोषाः व्यायच्छन्ति तनुम् दोषाः सर्वामापादमस्तकम् सर्वामापादमस्तकम् व्रणं मर्माश्रितं प्राप्य समीरणसमीरणात् व्रणम् मर्माश्रितम् प्राप्य समीरणसमीरणात् व्यायच्छन्ति तनुं दोषाः सर्वामापादमस्तकम् व्यायच्छन्ति तनुम् दोषाः सर्वामापादमस्तकम् व्रणं मर्माश्रितं प्राप्य समीरणसमीरणात् व्यायच्छन्ति तनुं दोषाः सर्वामापादमस्तकम् व्रणम् मर्माश्रितम् प्राप्य समीरणसमीरणात्
या यच्छन्ति तनुं दोषाः सर्वामापादमस्तकम् दृश्यतः पाण्डुगात्रस्य दृश्यतः पाण्डुगात्रस्य प्रणायामः सवर्जितः प्रणायामः सवर्जितः गते वेगे भवेत् स्वास्थ्यम् गते वेगे भवेत् स्वास्थ्यम् सर्वेष्वाक्षेपकेषु च सर्वेषु आक्षेपकेषु च दृश्यतः पाण्डुगात्रस्य प्रणायामः सवर्जितः दृश्यतः पाण्डुगात्रस्य प्रणायामः सवर्जितः गते वेगे भवेत् स्वास्थ्यम् सर्वेष्वाक्षेपकेषु च गते वेगे भवेत् स्वास्थ्यम् सर्वेष्वाक्षेपकेषु च दृश्यतः पाण्डुगात्रस्य प्रणायामः सवर्जितः गते वेगे भवेत् स्वास्थ्यम् सर्वेष्वाक्षेपकेषु च दृश्यतः पाण्डुगात्रस्य प्रणायामः सवर्जितः गते वेगे भवेत् स्वास्थ्यम् सर्वेष्वाक्षेपकेषु च जिह्वातिलेखनाच्छुष्क जिह्वातिलेखनाच्छुष्क भक्षणादभिघाततः भक्षणादभिघाततः कुपितो हनुमूलस्थः कुपितो हनुमूलस्थः स्रंसयित्वा निलोहनु स्रंसयित्वा निलोहनु जिह्वातिलेखनाच्छुष्कभक्षणादभिघाततः जिह्वातिलेखनाच्छुष्कभक्षणादभिघाततः कुपितो हनुमूलस्थः स्रंसयित्वा निलोहनु कुपितो हनुमूलस्थः स्रंसयित्वा निलोहनु जिह्वातिलेखनाच्छुष्कभक्षणादभिघाततः कुपितो हनुमूलस्थः स्रंसयित्वा निलोहनु जिह्वातिलेखनाच्छुष्कभक्षणादभिघाततः कुपितो हनुमूलस्थः स्रंसयित्वा निलोहनु करोति विवृतास्य त्वम् करोति विवृतास्य त्वम् अथवा संवृतास्य ताम् अथवा संवृतास्यताम् हनुस्रंसस्य तेन स्यात् अनुस्रंसस्य तेन स्यात् कृच्छ्राच्चर्वणभाषणम् पृच्छाच्चर्वणभाषणम् करोति विवृतास्य त्वमथवा संवृतास्य ताम् करोति विवृतास्य त्वमथवा संवृतास्यताम् हनुस्रंसस्य तेन स्यात् कृच्छ्राच्चर्वणभाषणम् अनुस्रंसस्य तेन स्यात् पृच्छाच्चर्वणभाषणम् करोति विवृतास्य त्वमथवा संवृतास्य ताम् हनुस्रंसस्य तेन स्यात् कृच्छ्राच्चर्वणभाषणम् करोति विवृतास्य त्वमथवा संवृतास्यताम् अनुस्रंसस्य तेन स्यात् पृच्छाच्चर्वणभाषणम् वाग्वाहिनी शिरा संस्थः वाग्वाहिनी शिरा संस्थः जिह्वां स्तम्भयते निलः जिह्वां स्तम्भयते निलः जिह्वास्तम्भस्य तेनान्न जिह्वास्तम्भस्य तेनान्न पानवाक्येष्वनीशता पानवाक्येष्वनीशता वाग्वाहिनी शिरा संस्थो जिह्वां स्तम्भयते निलः वाग्वाहिनी शिरा संस्थो जिह्वां स्तम्भयते निलः जिह्वास्तम्भस्य तेनान्न पानवाक्येष्वनीशता जिह्वास्तम्भस्य तेनान्न पानवाक्येष्वनीशता वाग्वाहिनी शिरा संस्थो जिह्वां स्तम्भयते निलः जिह्वास्तम्भस्य तेनान्न पानवाक्येष्वनीशता वाग्वाहिनी शिरा संस्थो जिह्वां स्तम्भयते निलः जिह्वास्तम्भस्य तेनान्न पानवाक्येष्वनीशता शिरसा भारहरणात् शिरसा भारहरणात् अतिहास्यप्रभाषणात् अतिहास्यप्रभाषणात् पुत्रासवक्त्रक्षवथोः पुत्रासवक्त्रक्षवथोः खरकार्मुककर्षणात् खरकार्मुककर्षणात्
शिरसा भारहरणादतिहास्यप्रभाषणात् शिरसा भारहरणादतिहास्यप्रभाषणात् उत्त्रासवक्त्रक्षवथोः खरकार्मुककर्षणात् उत्त्रासवक्त्रक्षवथोः खरकार्मुककर्षणात् शिरसा भारहरणादतिहास्यप्रभाषणात् उत्त्रासवक्त्रक्षवथोः खरकार्मुककर्षणात् शिरसा भारहरणादतिहास्यप्रभाषणात् उत्त्रासवक्त्रक्षवथोः खरकार्मुककर्षणात् विषमादुपधानाच्च विषमादुपधानाच्च कठिनानां च चर्वणात् कठिनानां च चर्वणात् वायुर्विवृद्धस्तैस्तैश्च वायुर्विवृद्धस्तैस्तैश्च वातलैरूर्ध्वमास्थितः वातलैरूर्ध्वमास्थितः विषमादुपधानाच्च कठिनानां च चर्वणात् विषमादुपधानाच्च कठिनानां च चर्वणात् वायुर्विवृद्धस्तैस्तैश्च वातलैरूर्ध्वमास्थितः वायुर्विवृद्धस्तैस्तैश्च वातलैरूर्ध्वमास्थितः विषमादुपधानाच्च कठिनानां च चर्वणात् वायुर्विवृद्धस्तैस्तैश्च वातलैरूर्ध्वमास्थितः विषमादुपधानाच्च कठिनानां च चर्वणात् वायुर्विवृद्धस्तैस्तैश्च वातलैरूर्ध्वमास्थितः वक्रीकरोति वक्त्रार्धम् वक्रीकरोति वक्त्रार्धम् उक्तं हसितमीक्षितम् उक्तं हसितमीक्षितम् ततोऽस्य कम्पते मूर्धा ततोऽस्य कम्पते मूर्धा वाक्सङ्गस्तब्धनेत्रता वाक्सङ्गस्तब्धनेत्रता वक्रीकरोति वक्त्रार्धमुक्तं हसितमीक्षितम् वक्रीकरोति वक्रार्धमुक्तं हसितमीक्षितम् ततोऽस्य कम्पते मूर्धा वाक्सङ्गस्तब्धनेत्रता ततोऽस्य कम्पते मूर्धा वाक्सङ्गस्तब्धनेत्रता वक्रीकरोति वक्त्रार्धमुक्तं हसितमीक्षितम् ततोऽस्य कम्पते मूर्धा वाक्सङ्गस्तब्धनेत्रता वक्रीकरोति वक्रार्धमुक्तं हसितमीक्षितम् ततोऽस्य कम्पते मूर्धा वाक्सङ्गस्तब्धनेत्रता दन्तचालस्वरभ्रंशः दन्तजालस्वरभ्रंशः श्रुतिहानिः क्षवग्रहः श्रुतिहानिः क्षवग्रहः गन्धाज्ञानं स्मृतेर्मोहः गन्धाज्ञानं स्मृतेर्मोहः त्रासः सुप्तस्य जायते त्रासः सुप्तस्य जायते दन्तचालस्वरभ्रंशश्रुतिहानिः क्षवग्रहः दन्तजालस्वरभ्रंशश्रुतिहानिः क्षवग्रहः गन्धाज्ञानं स्मृतेर्मोहस्त्रासः सुप्तस्य जायते गन्धाज्ञानं स्मृतेर्मोहस्त्रासः सुप्तस्य जायते दन्तचालस्वरभ्रंशश्रुतिहानिः क्षवग्रहः गन्धाज्ञानं स्मृतेर्मोहस्त्रासः सुप्तस्य जायते दन्तजालस्वरभ्रंशश्रुतिहानिः क्षवग्रहः गन्धाज्ञानं स्मृतेर्मोहस्त्रासः सुप्तस्य जायते निष्ठीवः पार्श्वतो यायात् निष्ठीवः पार्श्वतो यायात् एकस्याक्ष्णो निमीलनम् एकस्याक्ष्णो निमीलनम् जत्रोरूर्ध्वं वृजातीव्रा चत्रोरूर्ध्वं रुजातीव्रा शरीरार्धे धरेऽपि वा शरीरार्धे धरेऽपि वा निष्ठीवः पार्श्वतो यायादेकस्याक्ष्णो निमीलनम् निष्ठीवः पार्श्वतो यायादेकस्याक्ष्णो निमीलनम् जत्रोरूर्ध्वं वृजातीव्रा शरीरार्धे धरेऽपि वा यत्रोरूर्ध्वं रुजातीव्रा शरीरार्धे धरेऽपि वा निष्ठीवः
यष्ठीवः पार्श्वतो यायादेकस्याक्ष्णो निमीलनम् जत्रोरूर्ध्वं रुजातीव्रा शरीरार्धे धरेऽपि वा यष्ठीवः पार्श्वतो यायादेकस्याक्ष्णो निमीलनम् जत्रोरूर्ध्वं रुजातीव्रा शरीरार्धे धरेऽपि वा तमाहुरर्दितं केचित् तमाहुरर्दितं केचित् एकायाममथा परे एकायाममथा परे रक्तमाश्रित्य पवनः रक्तमाश्रित्य पवनः कुर्यान्मूर्धधराः शिराः कुर्यान्मूर्धधराः शिराः तमाहुरर्दितं केचिदेकायाममथा परे तमाहुरर्दितं केचिदेकायाममथा परे रक्तमाश्रित्य पवनः कुर्यान्मूर्धधराः शिराः रक्तमाश्रित्य पवनः कुर्यान्मूर्धधराः शिराः तमाहुरर्दितं केचिदेकायाममथा परे रक्तमाश्रित्य पवनः कुर्यान्मूर्धधराः शिराः तमाहुरर्दितं केचिदेकायाममथा परे रक्तमाश्रित्य पवनः कुर्यान्मूर्धधराः शिराः रूक्षाः सवेदनाः कृष्णाः रूक्षाः सवेदनाः कृष्णाः सोऽसाध्यस्यात् शिराग्रहः सोऽसाध्यस्यात् शिराग्रहः गृहीत्वार्धं तनोर्वायुः गृहीत्वार्धं तनोर्वायुः शिरास्नायूर्विशोष्य च शिरास्नायूर्विशोष्य च रूक्षाः सवेदनाः कृष्णाः सोऽसाध्यस्यात् शिराग्रहः रूक्षाः सवेदनाः कृष्णाः सोऽसाध्यस्यात् शिराग्रहः गृहीत्वार्धं तनोर्वायुः शिरास्नायूर्विशोष्य च गृहीत्वार्धं तनोर्वायुः शिरास्नायूर्विशोष्य च रूक्षाः सवेदनाः कृष्णाः सोऽसाध्यस्यात् शिराग्रहः गृहीत्वार्धं तनोर्वायुः शिरास्नायूर्विशोष्य च रूक्षाः सवेदनाः कृष्णाः सोऽसाध्यस्यात् शिराग्रहः गृहीत्वार्धं तनोर्वायुः शिरास्नायूर्विशोष्य च पक्षमन्यतरं हन्ति पक्षमन्यतरं हन्ति सन्धिबन्धान् विमोक्षयन् सन्धिबन्धान् विमोक्षयन् कृत्स्नोर्धकायस्तस्य स्यात् कृत्स्नोर्धकायस्तस्य स्यात् अकर्मण्यो विचेतनः अकर्मण्यो विचेतनः पक्षमन्यतरं हन्ति सन्धिबन्धान् विमोक्षयन् पक्षमन्यतरं हन्ति सन्धिबन्धान् विमोक्षयन् कृत्स्नोर्धकायस्तस्य स्यादकर्मण्यो विचेतनः कृत्स्नोर्धकायस्तस्य स्यादकर्मण्यो विचेतनः पक्षमन्यतरं हन्ति सन्धिबन्धान् विमोक्षयन् कृत्स्नोर्धकायस्तस्य स्यादकर्मण्यो विचेतनः पक्षमन्यतरं हन्ति सन्धिबन्धान् विमोक्षयन् कृत्स्नोर्धकायस्तस्य स्यादकर्मण्यो विचेतनः एकाङ्गरोगं तं केचित् एकाङ्गरोगं तं केचित् अन्ये पक्षवधं विदुः अन्ये पक्षवधं विदुः सर्वाङ्गरोगं तद्वच्च सर्वाङ्गरोगं तद्वच्च सर्वकायाश्रिते निले सर्वकायाश्रिते निले एकाङ्गरोगं तं केचिदन्ये पक्षवधं विदुः एकाङ्गरोगं तं केचिदन्ये पक्षवधं विदुः सर्वाङ्गरोगं तद्वच्च सर्वकायाश्रिते निले सर्वाङ्गरोगं तद्वच्च सर्वकायाश्रिते निले एकाङ्गरोगं तं केचिदन्ये पक्षवधं विदुः सर्वाङ्गरोगं तद्वच्च सर्वकायाश्रिते निले एकाङ्गरोगं तं केचिदन्ये पक्षवधं विदुः सर्वाङ्गरोगं तद्वच्च
शुद्धवातहतः पक्षः शुद्धवातहतः पक्षः कृच्छ्रसाध्यतमो मतः कृच्छ्रसाध्यतमो मतः कृच्छ्रस्त्वन्येन संसृष्टः कृच्छ्रस्त्वन्येन संसृष्टः विवर्ज्यः क्षयहेतुकः विवर्ज्यः क्षयहेतुकः शुद्धवातहतः पक्षः कृच्छ्रसाध्यतमो मतः शुद्धवातहतः पक्षः कृच्छ्रसाध्यतमो मतः कृच्छ्रस्त्वन्येन संसृष्टो विवर्ज्यः क्षयहेतुकः कृच्छ्रस्त्वन्येन संसृष्टो विवर्ज्यः क्षयहेतुकः शुद्धवातहतः पक्षः कृच्छ्रसाध्यतमो मतः कृच्छ्रस्त्वन्येन संसृष्टो विवर्ज्यः क्षयहेतुकः शुद्धवातहतः पक्षः कृच्छ्रसाध्यतमो मतः कृच्छ्रस्त्वन्येन संसृष्टो विवर्ज्यः क्षयहेतुकः आमबद्धाय नः कुर्यात् कामबद्धाय नः कुर्यात् संस्तभ्याङ्गं कफान्वितः संस्तभ्याङ्गं कफान्वितः असाध्यं हत सर्वेऽहम् असाध्यं हत सर्वेऽहं दण्डवद्दण्डकं मरुत् दण्डवद्दण्डकं मरुत् आमबद्धाय नः कुर्यात् संस्तभ्याङ्गं कफान्वितः कामबद्धाय नः कुर्यात् संस्तभ्याङ्गं कफान्वितः असाध्यं हत सर्वेऽहं दण्डवद्दण्डकं मरुत् असाध्यं हत सर्वेऽहं दण्डवद्दण्डकं मरुत् आमबद्धाय नः कुर्यात् संस्तभ्याङ्गं कफान्वितः असाध्यं हत सर्वेऽहं दण्डवद्दण्डकं मरुत् कामबद्धाय नः कुर्यात् संस्तभ्याङ्गं कफान्वितः असाध्यं हत सर्वेऽहं दण्डवद्दण्डकं मरुत् हंसमूलस्थितो वायुः हंसमूलस्थितो वायुः शिराः सङ्कोच्य तत्र गाः शिराः सङ्कोच्य तत्र गाः बाहुप्रस्पन्दितहरम् बाहुप्रस्पन्दितहरम् जनयत्यवबाहुकम् जनयत्यवबाहुकम् हंसमूलस्थितो वायुः शिराः सङ्कोच्य तत्र गाः हंसमूलस्थितो वायुः शिराः सङ्कोच्य तत्र गाः बाहुप्रस्पन्दितहरम् जनयत्यवबाहुकम् बाहुप्रस्पन्दितहरम् जनयत्यवबाहुकम् हंसमूलस्थितो वायुः शिराः सङ्कोच्य तत्र गाः बाहुप्रस्पन्दितहरम् जनयत्यवबाहुकम् हंसमूलस्थितो वायुः शिराः सङ्कोच्य तत्र गाः बाहुप्रस्पन्दितहरम् जनयत्यवबाहुकम् तलं प्रत्यङ्गुलीनां या तलम् प्रत्यङ्गुलीनां या कण्डरा बाहुपृष्ठतः कण्डरा बाहुपृष्ठतः बाहुचेष्टापहरणी बाहुचेष्टापहरणी विश्वाची नाम सा स्मृता विश्वाची नाम सा स्मृता तलं प्रत्यङ्गुलीनां या कण्डरा बाहुपृष्ठतः तलम् प्रत्यङ्गुलीनां या कण्डरा बाहुपृष्ठतः बाहुचेष्टापहरणी विश्वाची नाम सा स्मृता बाहुचेष्टापहरणी विश्वाची नाम सा स्मृता तलं प्रत्यङ्गुलीनां या कण्डरा बाहुपृष्ठतः बाहुचेष्टापहरणी विश्वाची नाम सा स्मृता तलम् प्रत्यङ्गुलीनां या कण्डरा बाहुपृष्ठतः बाहुचेष्टापहरणी विश्वाची नाम सा स्मृता वायुः कट्यां स्थितः सक्नः वायुः कट्यां स्थितः सक्नः कण्डरामाक्षिपेद्यदा कण्डरामाक्षिपेद्यदा तदा खञ्जो भवेज्जन्तुः तदा खञ्जो भवेज्जन्तुः पङ्गुः सक्नो द्वयोरपि पङ्गुः सक्नो द्वयोरपि वायुः कट्यां स्थितः सक्नः कण्डरामाक्षिपेद्यदा वायुः कट्यां स्थितः सक्नः कण्डरामाक्षिपेद्यदा तदा खञ्जो भवेज्जन्तुः पङ्गुः सक्नोर्द्वयोरपि तदा खञ्जो भवेज्जन्तुः पङ्गुः
सख्नोर्द्वयोरपि वायुः कट्यां स्थितः सख्नः कण्डरामाक्षिपेद्यदा तदा खञ्जो भवेज्जन्तुः पङ्गुः सख्नोर्द्वयोरपि वायुः कट्यां स्थितः सख्नः कण्डरामाक्षिपेद्यदा तदा खञ्जो भवेज्जन्तुः पङ्गुः सख्नोर्द्वयोरपि कम्पते गमनारम्भे कम्पते गमनारम्भे खञ्जन्निव च याति यः खञ्जन्निवचयाति यः कलाय खञ्जं तं विद्यात् कलाय खञ्जं तं विद्यात् मुक्तसन्धिप्रबन्धनम् मुक्तसन्धिप्रबन्धनम् कम्पते गमनारम्भे खञ्जन्निव च याति यः कम्पते गमनारम्भे खञ्जन्निवचयाति यः कलाय खञ्जं तं विद्यान्मुक्तसन्धिप्रबन्धनम् कलाय खञ्जं तं विद्यान्मुक्तसन्धिप्रबन्धनम् कम्पते गमनारम्भे खञ्जन्निव च याति यः कलाय खञ्जं तं विद्यान्मुक्तसन्धिप्रबन्धनम् कम्पते गमनारम्भे खञ्जन्निवचयाति यः कलाय खञ्जं तं विद्यान्मुक्तसन्धिप्रबन्धनम् शीतोष्णद्रवसंशुष्क शीतोष्णद्रवसंशुष्क गुरुस्निग्धैर्निषेवितैः गुरुस्निग्धैर्निषेवितैः जीर्णाजीर्णे तथा यास जीर्णाजीर्णे तथा यास संक्षोभस्वप्नजागरैः संक्षोभस्वप्नजागरैः शीतोष्णद्रवसंशुष्कगुरुस्निग्धैर्निषेवितैः शीतोष्णद्रवसंशुष्कगुरुस्निग्धैर्निषेवितैः जीर्णाजीर्णे तथा यास संक्षोभस्वप्नजागरैः जीर्णाजीर्णे तथा यास संक्षोभस्वप्नजागरैः शीतोष्णद्रवसंशुष्कगुरुस्निग्धैर्निषेवितैः जीर्णाजीर्णे तथा यास संक्षोभस्वप्नजागरैः शीतोष्णद्रवसंशुष्कगुरुस्निग्धैर्निषेवितैः जीर्णाजीर्णे तथा यास संक्षोभस्वप्नजागरैः सश्लेष्ममेधः पवनम् सश्लेष्ममेधः पवनम् आममत्यर्थसञ्चितम् आममत्यर्थसञ्चितम् अभिभूयेतरं दोषम् अभिभूयेतरं दोषम् ऊरु चेत्प्रतिपद्यते ऊरु चेत्प्रतिपद्यते सश्लेष्ममेधः पवनमाममत्यर्थसञ्चितम् सश्लेष्ममेधः पवनमाममत्यर्थसञ्चितम् अभिभूयेतरं दोषमूरु चेत्प्रतिपद्यते अभिभूयेतरं दोषमूरु चेत्प्रतिपद्यते सश्लेष्ममेधः पवनमाममत्यर्थसञ्चितम् अभिभूयेतरं दोषमूरु चेत्प्रतिपद्यते सश्लेष्ममेधः पवनमाममत्यर्थसञ्चितम् अभिभूयेतरं दोषमूरु चेत्प्रतिपद्यते सख्यस्थीनि प्रपूर्यान्तः सख्यस्थीनि प्रपूर्यान्तः श्लेष्मणास्तिमितेन तत् श्लेष्मणास्तिमितेन तत् तदा स्कभ्नाति तेनोरु तदा स्कभ्नाति तेनोरु स्तब्धौ शीतावचेतनौ स्तब्धौ शीतावचेतनौ सख्यस्थीनि प्रपूर्यान्तश्लेष्मणास्तिमितेन तत् सख्यस्थीनि प्रपूर्यान्तः श्लेष्मणास्तिमितेन तत् तदा स्कभ्नाति तेनोरु स्तब्धौ शीतावचेतनौ तदा स्तभ्नाति तेनोरु स्तब्धौ शीतावचेतनौ सख्यस्थीनि प्रपूर्यान्तश्लेष्मणास्तिमितेन तत् तदा स्कभ्नाति तेनोरु स्तब्धौ शीतावचेतनौ सख्यस्थीनि प्रपूर्यान्तः श्लेष्मणास्तिमितेन तत् तदा स्तभ्नाति तेनोरु स्तब्धौ शीतावचेतनौ परकीयाविव गुरु
परकीयाविव गुरु स्यातामतिभृशव्यथौ स्यातामतिभृशव्यथौ ध्यानाङ्गमर्दस्तैमित्य ध्यानाङ्गमर्दस्तैमित्य तन्द्राच्छर्द्यरुचिज्वरैः चन्द्राच्छर्द्यरुचिज्वरैः परकीयाविव गुरु स्यातामतिभृशव्यथौ परकीयाविव गुरु स्यातामतिभृशव्यथौ ध्यानाङ्गमर्दस्तैमित्य तन्द्राच्छर्द्यरुचिज्वरैः ध्यानाङ्गमर्दस्तैमित्य तन्द्राच्छर्द्यरुचिज्वरैः परकीयाविव गुरु स्यातामतिभृशव्यथौ ध्यानाङ्गमर्दस्तैमित्य तन्द्राच्छर्द्यरुचिज्वरैः परकीयाविव गुरु स्यातामतिभृशव्यथौ ध्यानाङ्गमर्दस्तैमित्य तन्द्राच्छर्द्यरुचिज्वरैः संयुतौ पादसदन संयुतौ पादसदन कृच्छ्रोद्धरणसुप्तिभिः कृच्छ्रोद्धरणसुप्तिभिः तमूरुस्तम्भमित्याहुः तमूरुस्तम्भमित्याहुः आढ्यवातमथा परे आढ्यवातमथा परे संयुतौ पादसदन कृच्छ्रोद्धरणसुप्तिभिः संयुतौ पादसदन कृच्छ्रोद्धरणसुप्तिभिः तमूरुस्तम्भमित्याहुराढ्यवातमथा परे तमूरुस्तम्भमित्याहुराढ्यवातमथा परे संयुतौ पादसदन कृच्छ्रोद्धरणसुप्तिभिः तमूरुस्तम्भमित्याहुराढ्यवातमथा परे संयुतौ पादसदन कृच्छ्रोद्धरणसुप्तिभिः तमूरुस्तम्भमित्याहुराढ्यवातमथा परे वातशोणितजशोफः वातशोणितजशोफः जानुमध्ये महारुजः जानुमध्ये महारुजः ज्ञेयः क्रोष्टुकशीर्षश्च ज्ञेयः क्रोष्टुकशीर्षश्च स्थूलः क्रोष्टुकशीर्षवत् स्थूलः क्रोष्टुकशीर्षवत् वातशोणितजशोफो जानुमध्ये महारुजः वातशोणितजशोफो जानुमध्ये महारुजः ज्ञेयः क्रोष्टुकशीर्षश्च स्थूलः क्रोष्टुकशीर्षवत् ज्ञेयः क्रोष्टुकशीर्षश्च स्थूलः क्रोष्टुकशीर्षवत् वातशोणितजशोफो जानुमध्ये महारुजः ज्ञेयः क्रोष्टुकशीर्षश्च स्थूलः क्रोष्टुकशीर्षवत् वातशोणितजशोफो जानुमध्ये महारुजः ज्ञेयः क्रोष्टुकशीर्षश्च स्थूलः क्रोष्टुकशीर्षवत् ऋक्पादे विषमन्यस्ते ऋक्पादे विषमन्यस्ते श्रमाद्वाजायते यदा श्रमाद्वाजायते यदा वातेन गुल्फमाश्रित्य वातेन गुल्फमाश्रित्य तमाहुर्वातकण्टकम् तमाहुर्वातकण्टकम् ऋक्पादे विषमन्यस्ते श्रमाद्वाजायते यदा ऋक्पादे विषमन्यस्ते श्रमाद्वाजायते यदा वातेन गुल्फमाश्रित्य तमाहुर्वातकण्टकम् वातेन गुल्फमाश्रित्य तमाहुर्वातकण्टकम् ऋक्पादे विषमन्यस्ते श्रमाद्वाजायते यदा वातेन गुल्फमाश्रित्य तमाहुर्वातकण्टकम् ऋक्पादे विषमन्यस्ते श्रमाद्वाजायते यदा वातेन गुल्फमाश्रित्य तमाहुर्वातकण्टकम् पार्ष्णिम् प्रत्यङ्गुलीनां या पार्ष्णिम् प्रत्यङ्गुलीनां या कण्डरामारुतार्दिता कण्डरामारुतार्दिता सख्युत्क्षेपम् निगृह्णाति सत्कृक्षेपम् निगृह्णाति गृध्रसीं ताम् प्रचक्षते गृध्रसीं ताम् प्रचक्षते पार्ष्णिम्
प्रत्यङ्गुलीनां या कण्डरामारुतार्दिता पार्ष्णिम् प्रत्यङ्गुलीनां या कण्डरामारुतार्दिता सख्युत्क्षेपं निगृह्णाति गृध्रसीं तां प्रचक्षते सख्युत्क्षेपम् निगृह्णाति गृध्रसीं तां प्रचक्षते पार्ष्णिं प्रत्यङ्गुलीनाप्या कण्डरामारुतार्दिता सख्युत्क्षेपं निगृह्णाति गृध्रसीं तां प्रचक्षते पार्ष्णिम् प्रत्यङ्गुलीनां या कण्डरामारुतार्दिता सख्युत्क्षेपम् निगृह्णाति गृध्रसीं तां प्रचक्षते विश्वाची गृध्रसी चोक्ता विश्वाची गृध्रसी चोक्ता खल्ली तीव्ररुजान्विते खल्ली तीव्ररुजान्विते हृष्येते चरणौ यस्य दृश्येते चरणौ यस्य भवेतां च प्रसुप्तवत् भवेतां च प्रसुप्तवत् विश्वाची गृध्रसी चोक्ता खल्ली तीव्ररुजान्विते विश्वाची गृध्रसी चोक्ता खल्ली तीव्ररुजान्विते हृष्येते चरणौ यस्य भवेतां च प्रसुप्तवत् दृश्येते चरणौ यस्य भवेतां च प्रसुप्तवत् विश्वाची गृध्रसी चोक्ता खल्ली तीव्ररुजान्विते हृष्येते चरणौ यस्य भवेतां च प्रसुप्तवत् विश्वाची गृध्रसी चोक्ता खल्ली तीव्ररुजान्विते दृश्येते चरणौ यस्य भवेतां च प्रसुप्तवत् पादहर्षः स विज्ञेयः पादहर्षस्य विज्ञेयः कफमारुतकोपजः कफमारुतकोपजः पादयोः कुरुते दाहम् पादयोः कुरुते दाहम् पित्तासृक्सहितो निलः पित्तासृक्सहितो निलः पादहर्षः स विज्ञेयः कफमारुतकोपजः पादहर्षस्य विज्ञेयः कफमारुतकोपजः पादयोः कुरुते दाहम् पित्तासृक्सहितो निलः पादयोः कुरुते दाहम् पित्तासृक्सहितो निलः पादहर्षः स विज्ञेयः कफमारुतकोपजः पादयोः कुरुते दाहम् पित्तासृक्सहितो निलः पादहर्षस्य विज्ञेयः कफमारुतकोपजः पादयोः कुरुते दाहम् पित्तासृक्सहितो निलः विशेषतश्चङ्क्रमिते विशेषतश्चङ्क्रमिते पाददाहं तमादिशेत् पाददाहम् तमादिशेत् विशेषतश्चङ्क्रमिते पाददाहं तमादिशेत् विशेषतश्चङ्क्रमिते पाददाहम् तमादिशेत् इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायाम् तृतीये निदानस्थाने वातव्याधिनिदानं नाम पञ्चदशोऽध्यायः।